भगवतेश्वरो नमो नमः। ॐ नीलाञ्चलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। ॐ नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। अहं मूढः आनन्दप्रधानः अद्य सर्वजनेभ्यो कोटि नमो नमः करोमि। अद्य सर्वान् पितामह भीष्मस्य जन्मकथा कथयामि। पितामह भीष्मः किमर्थं महाप्रयाणः अभवत्? पितामह भीष्मः किमर्थ पुरुषः आसीत्? पितामह भीष्मः कथम् आजीवनं ब्रह्मचर्यव्रत पालनम् अकुर्वन्? पितामह भीष्मः किमर्थः तस्मिन् हस्ते तस्य मृत्युः आसीत्? कः तं एषः वरः प्रदानम् अकुर्वन्? किञ्चित् समयं मनोतनसहकारे श्रवणं करोतु। क्रमशः भवान् सर्ववृत्तान्तः कथनार्थम् अभिप्रायः करोमि। भवतः सर्वं हृदये किञ्चित् ज्ञानास्ति। पितामह भीष्मस्य बाल्यनाम देवव्रतः आसीत्। तस्य पिता शान्तनुः आसीत्। तस्य माता गङ्गा आसीत्। शान्तनु पूर्वजन्मे महाराजा महाभीष आसीत्। सः अनेकाः यज्ञानुष्ठानाः अकुर्वन्। तस्य फलेन सः स्वर्गपुरम् अधिकारम् अकुर्वन्। एकदा ब्रह्मलोके प्रजापति ब्रह्मा सम्मुखे सर्वदेवगणाः विराजमानं कुर्वन्ति। तेषु सर्वदेवेषु एकः महाभीषः आसीत्। तस्मिन् समये तत्र माता गङ्गा आगच्छत्। माता गङ्गां दृष्ट्वा महाभीषः
प्रेम प्रेमः अभवत्। माता गंगां सह पश्यति। प्रेम अभिलाषे पश्यति। नयनम एकान्नचित्ते पश्यति। अतः प्रजापति ब्रह्मा महाविषं च गंगाम अभिशापं प्रदानं करोति च वदति। उभयो मृत्युलोके जन्मग्रहणं भवतः तथास्तु इति। ततः परवर्ती काले महाभिषः शांतानु नामधारी राजा भवति च अपरपक्षे माता गंगा मध्य अवतारं ग्रहणं करोति। गंगा स्वर्गरे सुरेश्वरी, मर्त्यरे भगवती, भगीरथी। स्वर्गरे सुरेश्वरी, मर्त्यरे भगीरथी नामे विख्यातः। ततः शांतानु च गंगा मध्ये विवाह संपन्नः भवति। शांतानु राजा शांतानु जः हस्तिनापुरस्य राजा आसीत्। शांतानु च गंगा मध्ये विवाह संपन्नः भवित्वा माता उभयस्य शांतानु च गंगा उभयस्य अर्थात शांतानोः च गंगायाः अष्टम सन्तानाः जन्मग्रहणं कुर्वन्ति। एषः अष्टम सन्तानाः पूर्वजन्मे वसु आसीत्। महर्षि वसिष्ठस्य अभिशापं लभित्वा अष्ट वसु परवर्ती काले शांतानु च गंगा गर्भे अष्ट सन्तानाः रूपे जन्मग्रहणं कुर्वन्ति। माता गंगा एकः परम एकः सप्त सन्तानं गंगाजले प्रवहति। एतत् कृत्वा सप्तवसुः मृत्युलोकात् विमुक्ताः भवन्ति च। यदा अष्टम सन्तानः अर्थात अष्टम वसुं गंगाजले प्रवहति समये शांतानु तत्र आगत्य तं न प्रवहति इति वारणं कृत्वा तं प्रतिपालनं करणार्थं परामर्शः ददाति। एतत् वचनं श्रुत्वा माता गंगा तं अर्थात वसुं मा प्रवहति तं पुत्ररूपेण प्रतिपालनं करोति। ततः सः वसुः सः
बालकः परवर्तिकाले देवव्रत नामे विख्यातः भवति। यदा देवव्रतः यौवनावस्थायां पदार्पणं करोति तं धृत्वा माता गंगा सन्तानं समीपम् आगच्छति। माता गंगा तस्याः स्वामी सन्तानं देवव्रतं समर्पणं करोति। ततः सा तस्मात् प्रत्यागच्छन्ति च माता गंगा। सः देवव्रतः परवर्ती समये पितामह भीष्म नामे विख्यातः भवति। ततः पितामह भीष्म किमर्थं भवति, पितामह भीष्मः किमर्थं भवति, एतत् विषये किञ्चित् सम्भाषणं करोमि। यदा युष्माकं सम्मुखे कथयामि, सन्तानोः प्रथमपत्नी गंगा आसीत्, परन्तु शान्तनोः द्वितीयपत्नी अपि माता सत्यवती आसीत्। सत्यवती यदा शान्तानु च सत्यवती मध्ये प्रेमः जन्म अभवत्, प्रेममिलनं जन्म अभवत्। राजा शान्तानु सत्यवतीं विवाहं करणार्थम् अभिप्रायः कृत्वा वारं विफलं भवति। फलतः शान्तानु मने शान्तानु हृदये विषादः जाग्रतः अभवत्, गभीरविषादः जाग्रतः अभवत्। परन्तु तस्य उपायः अस्ति, उपायः आसीत् च। एतत् विषयः केवलं शान्तानोः अंगरथी अर्थात अश्वारोही जानाति। एकदा मृगया राजा शान्तानु आगच्छति। किञ्चित् कालं मृगया कृत्वा सायंकालः भवति, परन्तु हस्तिनापुरं मा प्रत्यावर्तनं करोति। ततः देवव्रतः शङ्कायाः आसीत्। शङ्कायां परिपूर्णः देवव्रतः शान्तानु समीपम् अर्थात् तस्य पिता शान्तानु समीपम् आगच्छति। ततः सर्ववृत्तान्तः देवव्रतः प्राप्तं करोति। ततः देवव्रतः तस्य माता, तस्य द्वितीय माता सत्यवतीं समीपं गत्वा सर्ववृत्तान्तः तस्य पितुः सर्ववृत्तान्तः वदति। सत्यवती शान्तानु विवाहं कृत्वा विवाहकरणार्थ अभिलाषः आसीत्, परन्तु सत्यवती पिता निषादराजः मा समर्थनं करोति। कारणं विषादराजः हृदये
एकम् अभिलाषम् आसीत्। सः अभिलाषः सत्यवती पुत्रः हस्तिनापुरस्य हस्तिनापुरस्य युवराज भवित्वा सिंहासनोपरि उपवेशनं करिष्यति, एषः देवव्रतं कथयति। ततः देवव्रतः पिता शान्तनु च माता सत्यवती प्रेमं सम्मानं कृत्वा आजीवनं ब्रह्मचारीरूपे सर्वदेवानां नामाः शपथं कृत्वा आजीवनं ब्रह्मचारीरूपेण प्रतिज्ञाबद्धः अभवत्। ततः देवव्रतस्य एतत् प्रतिज्ञा श्रुत्वा देवव्रतस्य नाम पितामहः भीष्मः भवति। ततः परं देवव्रतः पितामहः भीष्मरूपेण जगते विख्यातः अभवत्। भीष्म अर्थात् प्रतिज्ञा शपथं यदा देवव्रतः शपथं ग्रहणं करोति, ततः परं देवव्रतस्य नाम पितामहः भीष्मः कथ्यते। भीष्मः अर्थात् शपथः प्रतिज्ञा इति। भीष्मशब्दस्य को अर्थः न, भीष्मशब्दस्य अर्थः प्रतिज्ञा शपथः। ततः ततः भीष्मः हस्तिनापुरस्य सिंहासनं रक्षाकरणार्थं पिता शान्तनु च माता सत्यवती शपथं प्रदानं कृत्वा हस्तिनापुरस्य सिंहासनरक्षाकरणार्थम् आजीवनं ब्रह्मचारीरूपेण प्रतिज्ञाबद्धः अभवत्। ततः सः आजीवनं ब्रह्मचारी आसीत्। एतत् सर्ववृत्तान्तं श्रुत्वा पिता शान्तनु देवव्रतं भीष्मम् एकः वरः प्रदानं करोति। किं यदा तुम स्वयं मृत्युं कामनां मा करोतु, तस्मिन् सम्मुखे मृत्युः मा आगच्छति। अर्थात् देवव्रतं भीष्मं भवतः अमरः आसीत्। यदा भीष्मः मृत्युं कामनां मा करोति, ततः उपरि मृत्युः मा आगच्छति। अतः पितामहः भीष्मस्य हस्ते तस्य मृत्युः आसीत्। अर्थात् सः यदा मृत्युं स्मरति तदा मृत्युः तस्य सम्मुखे आगच्छति, नतुवा मृत्युः तस्य छायापि मा स्पर्शयति। ततः शान्तनु च सत्यवती द्वयः पुत्रः अभवत्। चित्रांगद विचित्रबीर्यः। तौ द्वौ पुत्रौ मृत्युवरणं भवतः। ततः सिंहासनस्य रक्षाकरणार्थं च हस्तिनापुरं वासी
सुशासनं करणार्थं सत्यवती ततः तस्याः प्रथमपुत्रं पराशरस्य बीजात् जातः महर्षि वेदव्यासः आसीत्। ततः श्रवणं करोतु। सत्यवती मानसस्वामी पराशरः आसीत्। अर्थात सत्यवती माता सत्यवती प्रथम स्वामी पराशरः आसीत्। पराशरः मानसस्वामी आसीत् एवं पराशर च सत्यवती बीजात् वेदव्यासः जन्मं ग्रहणं करोति। द्वितीयतः सत्यवती द्वितीयस्वामी सन्तानो आसीत्। अतः सत्यवती तस्याः प्रथमं सन्तानं वेदव्यासम् आमन्त्रणं कृत्वा वेदव्यासस्य बीजात् अम्बिका बीजात् धृतराष्ट्रः पाण्डुः च विदुरः इति त्रयः सन्तानाः प्राप्तं कुर्वन्ति। अर्थात अंबिका अम्बालिका एवं एका दासी कन्या गर्भात् धृतराष्ट्रः अंबिका गर्भात् पाण्डुः अम्बालिका गर्भात् च विदुरः एक दासी कन्या गर्भात् एषः रूपेण त्रयः सन्तानाः जन्मग्रहणं कुर्वन्ति। परन्तु धृतराष्ट्रः आजीवनम् अन्धः आसीत्। पाण्डुः आजीवनं रोगग्रस्तः आसीत्। विदुरः आजीवनं महान् ज्ञानी आसीत्। अतः सर्वप्रथमः हस्तिनापुरस्य राजा पाण्डुः आसीत्। ततः परं धृतराष्ट्रः आसीत् च विदुरः महामन्त्री आसीत्। एषः रूपेण हस्तिनापुरस्य शासनं कालातीतम् अभवत्। ततः धृतराष्ट्रस्य 100 पुत्राः सन्ति और एकं कन्या आसीत्। अर्थात मोटपोरी धृतराष्ट्रस्य 101 सन्तानाः आसीत्। प्रथमपुत्रः दुर्योधनः च शेषसन्तानः कन्या दुःशीला आसीत्। अपरपक्षे पाण्डुः पञ्चपुत्राः आसीत्। ज्येष्ठपुत्रः युधिष्ठिरः आसीत्। कनिष्ठपुत्रः सहदेवः आसीत्। राजा परवर्तीकाले राजा युधिष्ठिरः च राजा दुर्योधन मध्ये अनेक अमोतपोषणं भवति। परस्पर ईर्ष्याद्वेषं कुर्वतः। अर्थात अभिमानी दुर्योधनः युधिष्ठिरं
हस्तिनापुरस्य सिंहासनं मा ददाति तं पशाखेले विफलं कृत्वा दुर्योधनः हस्तिनापुरस्य राजा भवति और तं अज्ञातवासं प्रेषयति। एषः रूपेण महाभारतयुद्धस्य सूत्रपातः अभवत्। महाभारतयुद्धे धर्मपक्षे पंच पांडवाः सन्ति और अधर्मपक्षे महामानी दुर्योधनः आसीत्। अतः धर्मस्य उदयः भवति, धर्मस्य विजयः भवति, पंच पांडवानां विजयं भवन्ति। ततः महाभारत युद्धसमये पितामहः भीष्मः अर्जुनस्य गाण्डीवस्य माध्यमेन पितामहः भीष्मः शरशय्यायां शयनं करोति। कारणं पितामहः भीष्मः अमरवर आसीत्, तस्य हस्ते मृत्युः आसीत्। अतः पितामहः भीष्मस्य मृत्युः मा भवति। यदा अष्टादिनव्यापी महाभारतयुद्धं समापनं भवति, युद्धं समाप्ते प्रभु श्रीकृष्णस्य परामर्श अनुयायी पंच पांडवाः श्रीकृष्णेन सह गच्छन्ति पितामह भीष्मं सम्मुखं। कारणं पितामह भीष्मं श्रीकृष्णः दर्शनं प्रदानार्थं तत्र गच्छन्ति। अपरपक्षे पितामह भीष्मात् युधिष्ठिरः किञ्चित् धर्मशास्त्रः सुशासनकरणार्थं लब्धतु इति श्रीकृष्णस्य हृदये अभिलाषमासीत्। ततः यदा पंचपाण्डवाः च श्रीकृष्णः पितामह भीष्मं सम्मुखं गच्छन्ति, तदा पितामह भीष्मः श्रीकृष्णं दर्शनं कृत्वा तस्य जीवनं धन्यं करोति। कारणं पितामह भीष्मः जानाति मम मृत्युसमये अहं चतुर्भुजं रूपं श्रीकृष्णं पश्यामि। एषः विलासः पितामह भीष्मस्य हृदये आसीत्। अतः एतत् सर्वं ज्ञात्वा अन्तर्यामी परमात्मा प्रभु श्रीकृष्णः तत्र गच्छति। तस्मिन् पितामह भीष्मस्य सम्मुखे चतुर्भुज रूपं प्रदानं करोति। एतत् दृष्ट्वा पितामह भीष्मः तस्मिन् हृदये तन मन समर्पणं कृत्वा महान् महाप्रयाणः अभवत्। कारणं तस्य हस्ते मृत्युः आसीत्, अर्थात् पितामह भीष्मस्य हस्ते मृत्युः आसीत्। अतः पितामह भीष्मः प्रभु श्रीकृष्णं दृष्ट्वा चतुर्भुजं रूपं दृष्ट्वा पितामह भीष्मः तस्मिन् समये तस्य प्राणवायुः अर्पणः करोति। प्राणवायु पूर्वतः श्रीकृष्णः पितामह भीष्मं पृच्छति, पितामह भवतः युधिष्ठिरं किञ्चित् ज्ञानं प्रदानं करोतु। फलेन
युधिष्ठिरः सुशासनकरणार्थं समर्थः भवतु। ततः पितामहः च युधिष्ठिरमध्ये अनेककालं शास्त्रं चर्चा आलोचना पर्यालोचना भवति। यदा पितामहः भीष्मं प्रभु श्रीकृष्णः चतुर्भुजं रूपं प्रदानं करोति, तस्मिन् समये स्वर्गमर्त्यपातालस्य सर्वदेवगणाः सर्वमुनयोः ऋषयोः एतत् रूपं पश्यन्ति, सर्वे पितामह भीष्मस्य प्रभु श्रीकृष्णस्य जयगानं कुर्वन्ति। धन्य धन्य पितामह भीष्मस्य जीवनं, धन्य धन्य पितामह भीष्मस्य जीवनं। कारणं पितामह भीष्मं मृत्युः पूर्वं चतुर्भुजं रूपं पश्यति। एषः एकः दुर्लभः मुहूर्तः। कारणं मृत्युः पूर्वं भगवान् पश्यति भीष्मः चतुर्भुजं रूपेण। अतः पितामह भीष्मः किमर्थं प्रभु श्रीकृष्णं चतुर्भुजरूपेण पश्यति? कारणं पितामह भीष्मः आजीवनं ब्रह्मचारी भवति। मा विवाहं करोति, तस्य फलतः पितामह भीष्मः अद्य प्रभु श्रीकृष्णं चतुर्भुजं रूपं पश्यति। एषः एक दुर्लभः मुहूर्तः। अतः पितामह भीष्मस्य देवव्रतस्य अर्थात् पूर्वनामं पितामह भीष्मस्य पूर्वनामं देवव्रतः आसीत्। देवव्रतस्य पितामह भीष्मस्य जीवनं सफलं भविष्यति, सफलं भवति। पितामह भीष्मः एकाधारेण महान् ज्ञानी, महान् सत्यवादी, महान् तपस्वी, महान् साधु, महान् योद्धा आसीत्। पितामह भीष्मः तस्मिन् जीवनकाले कदापि युद्धक्षेत्रे पराजयं मा भवति, पराजयं न भवति। कारणं पितामह भीष्मस्य गुरु परशुरामः आसीत्। एकदा परशुराम च पितामह भीष्म मध्ये युद्धम् अभवत्। उभय समकक्षः आसीत्। अतः सः पितामह सत्यबलेन च महान् साधु बलेन ब्रह्मचारी फलेन सः मृत्युः पूर्वं स्वयं विष्णुं चतुर्भुजरूपेण पश्यति। अतः तस्य जीवनं धन्यं भवति। यदा पितामह भीष्मस्य प्राणवायुः समर्पणम् अभवत्, तदा स्वर्गात् आकाशात् सर्वदेवगणाः पुष्पं वर्षणं कुर्वन्ति। धन्य धन्य पितामह भीष्मस्य जीवनं, धन्य धन्य पितामह भीष्मस्य जीवनम् इति सर्वे वदन्ति। एषः रूपेण मम अद्य अभिभाषणम् अत्र समापयति। धन्यवादः। जय जगन्नाथः, जय जगन्नाथः। पुनरापि अहं मूढः आनन्दप्रदानः सर्वो जनेभ्यः कोटि नमो नमः करोमि। जय जगन्नाथः, जय जगन्नाथः।